भूमिर्न तोयन्न तेजो न वायुः न खन्नेन्द्रियं वा न तेषां समूहः अनैकान्तिकत्वात् सुषुप्त्येकसिद्धः तदेको वसिष्ठः शिवः केवलोऽहम्। एतेन द्वैतज्ञानेन अद्वैतज्ञानस्य बाधो निरस्तः। पूर्वोक्तेनैव हेतुना द्वैतज्ञानेन इत्युक्ते श्रुतिवाक्यैः द्वैतप्रतिपादकैः श्रुतिवाक्यैः यद् द्वैतज्ञानम् उदेति तेन द्वैतज्ञानेन अद्वैतज्ञानस्य बाधो न भवति। कस्मादिति चेत् अद्वैते एव श्रुतीनां प्रामाण्यात् अद्वैतज्ञानस्यैव बलवत्तरत्वात् द्वैताभासवाक्यैः जायमानेन ज्ञानेन अद्वैतस्य बाधो न भवति इत्येतत् सिद्धम्। घटादिद्वैतज्ञानस्यापि अद्वैतसन्मात्रांशे अज्ञाते प्रामाण्याभ्युपगमाच्च। इदानीं प्रत्यक्षादिभिः प्रमाणैः जायमानेन ज्ञानेन अद्वैतज्ञानस्य बाधो न भवति वा इति चेत् प्रत्यक्षादिभिरपि प्रमाणैः यज्ञानं जायते तेनापि अद्वैतज्ञानं न बाध्यते। कुतः? प्रत्यक्षादिभिर्यज्ञानं जायते तस्य अद्वैतज्ञानेन सह विरोधः एव नास्ति। यदि विरोधः अस्ति तदैव तज्ज्ञानम् अद्वैतज्ञानस्य बाधने समर्थं स्यात्। किन्तु अत्र प्रत्यक्षादिभिः यज्ञानं जायते तस्य अद्वैतज्ञानेन विरोधः एव नास्ति। कुतो विरोधः नास्ति? घटादिद्वैतज्ञानस्य अपि अद्वैतसन्मात्रांशे अज्ञाते एव प्रामाण्याभ्युपगमात्। प्रत्यक्षादिभिः अन्यैः प्रमाणैः यज्ञानं जायते तेषां प्रामाण्यं कस्मिन् अंशे वर्तते इति चेत् अद्वैतसन्मात्रांशे एव वर्तते। यथा घटः, अयं घटः इति यत् प्रत्यक्षज्ञानं वर्तते तत्र घटांशे प्रत्यक्षज्ञानस्य प्रामाण्यमेव नास्ति।
घटज्ञानस्य प्रामाण्यं सन्मात्रांशे एव अस्ति। तस्मात् तस्य श्रौतेन अद्वैतज्ञानेन तस्य विरोधः नास्ति। तस्मात् प्रत्यक्षादिभिः प्रमाणैः अपि अद्वैतज्ञानं न बाध्यते। इदानीं प्रत्यक्षादीनां सन्मात्रांशे एव प्रामाण्यम् इति कथमुच्यते इति प्रश्नः स्यात्। तदा सिद्धान्ती भूते ज्ञानाज्ञानयोः समानाश्रय विषयत्वनियमात् ज्ञानाज्ञानयोः आश्रयः विषयश्च समानः स्यात् इति नियमः अस्ति। नाम यः ज्ञानस्य आश्रयो भवितुमर्हति सः एव अज्ञानस्यापि आश्रयः स्यात्। यः ज्ञानस्य विषयो भवति सः एव अज्ञानस्यापि विषयो भवितुमर्हति इति ज्ञानाज्ञानयोः समानाश्रय विषयत्व नियमो वर्तते। तस्मात् इदानीम् उच्यते जडे च प्रमाण प्रयोजनाभावेन अज्ञानानभ्युपगमात्। अस्माभिः जडे अज्ञानं न अभ्युपगम्यते। जडे अज्ञानं न अभ्युपगम्यते इत्युक्ते जडः कोऽपि पदार्थः अज्ञानस्य विषयो न भवति इत्यर्थः। घटः इत्ययं जडः कश्चन पदार्थः। अयं जडः अज्ञानस्य विषयः भवति इति अस्माभिर्न अभ्युपगम्यते। कुतः? जडे प्रमाण प्रयोजन अभावेन। जडे विषये प्रमाण प्रयोजनं नास्ति। तस्य प्रमाण व्यापारस्य प्रयोजनमेव नास्ति। कुतः प्रमाण व्यापार प्रयोजनं नास्ति इत्युक्ते यत्र आवरणं वर्तते तत्रैव प्रमाण व्यापारस्य प्रयोजनम् अस्ति। आवरण निवृत्त्यर्थं प्रमाण व्यापारः अपेक्षितो भवति। किन्तु जडे आवरणम् एव नास्ति। तत्र आवरणस्य अपेक्षा एव नास्ति। इत्युक्ते यत्र चैतन्यं वर्तते, यत्र भानं वर्तते, तत्रैव तस्य भानस्य आवरणम् अपेक्षितं भवति। नाम दृष्टान्तरूपेण मया उच्यते, यत्र प्रकाशः अस्ति, अस्मिन् प्रकोष्ठे यदि प्रकाशः अस्ति तदा अस्मिन् प्रकोष्ठे वर्तमानं किञ्चित् वस्तु बहिस्तिष्ठद्भिः न द्रष्टव्यम् इति विचिन्त्य मया किञ्चित् आवरणं स्थाप्यते तत्र। नाम यत्र प्रकाशः अस्ति तत्रैव आवरणम् अपेक्षितम्। यत्र प्रकाशः एव नास्ति, एकः कश्चन अंधकारमयः प्रकोष्ठः, कस्मिंश्चित् प्रकोष्ठे प्रकाशः एव नास्ति इति चेत् तत्र विद्यमानं किञ्चित् वस्तु तस्य आवरणं न अपेक्षितम्। अंधकारवशादेव तस्य दर्शनम् अन्यैः न भवति इत्यतः तस्य कृते अन्यत् किञ्चित् आवरणं न अपेक्षितम्। तथैव
अत्रापि यः पदार्थः स्वयमेव जडः तत्र प्रकाशस्य आवरणं न अपेक्षितं भवति, किन्तु चैतन्यं स्वप्रकाशं भवति। चैतन्यस्य स्वप्रकाशत्वात् तस्य आवारकं किञ्चित् अपेक्षितं भवति। तस्मात् चैतन्ये एव आवरणस्य कृत्यं वर्तते, जडे आवरणस्य किमपि कृत्यं नास्ति इत्यभिप्रायः। तस्मात् जडे अज्ञानं न अभ्युपेयते। वेदान्तिभिः जडे अज्ञानं नाम जडस्य अज्ञान विषयत्वं न अभ्युपेयते इत्यर्थः। जडे च प्रमाण प्रयोजनाभावेन तत्र प्रमाण प्रयोजनं नास्ति, नाम आवरण निवृत्ति रूपं प्रमाण प्रयोजनं तत्र नास्ति इति अज्ञानानभ्युपगमात् तत्र अज्ञानं न अभ्युपेयते। तदवच्छिन्न किमस्ति, तदवच्छिन्न चैतन्याज्ञानादेव तत्रापि अज्ञान व्यवहारोपपत्तेः। यदि जडे अज्ञानं न अंगीक्रियते तर्हि घटमहं न जानामि इत्यनुभवस्य का गतिः? अहं घटं न जानामि इति जडविषयकम् अज्ञानम् अस्माभिरनुभूयते, तस्य का गतिः इति वक्तव्यं भवति। अपि च घटं जानामि इति घटविषयिका प्रमा अस्माभिरनुभूयते। तस्मात् तत्र घटविषयिका प्रमा अस्ति, नाम घटे प्रमाण प्रवृत्तिर्भवति इत्यपि अस्माकम् अनुभवः। अस्यापि का गतिः इति वक्तव्यं भवति। तदा सिद्धान्ती ब्रूते यद् घटमहं न जानामि इति घटविषयक अज्ञानस्य प्रतीतिर्भवति, तत्र वस्तुगत्या अज्ञानस्य विषयः घटो न भवति। घटः वस्तुगत्या अज्ञानस्य विषयो न भवति। घटावच्छिन्नं यत् चैतन्यं वर्तते, चैतन्यं सर्वत्र वर्तते, तस्मात् तत् चैतन्यं घटे अपि वर्तते। यत् चैतन्यं घटप्रदेशे वर्तते तद् घटावच्छिन्नं चैतन्यम् इत्युच्यते। यथा घटावच्छिन्नः आकाशः इति, तथैव घटावच्छिन्नं चैतन्यम्। घटावच्छिन्न चैतन्यमेव अज्ञानम् आवृणोति इत्युक्ते यदस्माभिः घटाज्ञानम् इति अनुभूयते तद् वस्तुगत्या घटाज्ञानं न भवति, किन्तु घटावच्छिन्न चैतन्यम् आवृत्य वर्तमानम् अज्ञानं भवति। नाम घटावच्छिन्न चैतन्य विषयकम् अज्ञानं वर्तते, न तु घट विषयकम् अज्ञानम्। तदवच्छिन्न चैतन्याज्ञानादेव नाम घटादि जडवस्तु अवच्छिन्न चैतन्याज्ञानादेव तत्रापि नाम घटादिषु अपि जडपदार्थेषु अपि अज्ञानं व्यवहारोपपत्तेः। तत्रापि अज्ञान व्यवहारः उपपद्यते। घटमहं न जानामि इति व्यवहारः उपपद्यते। कथं? घटावच्छिन्नं यत् चैतन्यं वर्तते तत् आवृतं तिष्ठति।
यदा घटावच्छिन्नं चैतन्यम् आवृतं तिष्ठति तदा तत्र घटो न भासते। कुतः? यत् चैतन्यं घटं भासयति तत् चैतन्यम् आवृतं वर्तते इत्यर्थः। नाम तत्र प्रकाशस्य आवरणम् अपेक्षितम्। अत्र यदि अस्य आवरणं क्रियते इत्युक्ते इदं पुस्तकं मम हस्ते वर्तते, अस्य आवरणं कथं क्रियते इत्युक्ते यः प्रकाशः इमं पुस्तकं प्रकाशयति तं प्रकाशं यदि अहम् आवृणोमि तदा इदं पुस्तकं न भासेत। इत्युक्ते यदि प्रकाशः आवृतो भवति तदा पुस्तकस्य भानं न भवति। तस्मात् अस्माकं व्यवहारः कथं भवति इति चेत् पुस्तकम् आवृतम् इत्यस्माकं व्यवहारः स्यात्। पुस्तकम् आवृतं तस्मात् पुस्तकं न पश्यामि इति व्यवहारः स्यात्। वस्तुगत्या तत्र पुस्तकं न आवृतं, तत्र पुस्तकप्रकाशक प्रकाशः आवृतो भवति। अवगम्यते इति मन्ये। तथैव अत्रापि जडेषु पदार्थेषु वस्तुतः जडः स्वयं न आवृतो भवति अज्ञानेन। किमावृतं भवति इति चेत् जडावच्छिन्नं जडपदार्थावच्छिन्नं चैतन्यम् आवृतं भवति। यदा जडावच्छिन्नं चैतन्यम् आवृतं भवति तदा जडोऽयम् आवृतः, अयं जडः पदार्थः आवृतः इत्यस्माकम् अनुभवो भवति इति तादृशस्य अनुभवस्य उपपादनम्। तथैव यदा घटमहं जानामि इति घटज्ञानं जायते तत्र वस्तुगत्या किं भवति इति चेत् या प्रमाणप्रवृत्तिर्भवति सा जडात्मके घटे न भवति, सा तु चैतन्ये एव भवति। वस्तुगत्या चैतन्यमेव तत्र प्रमाणस्य विषयो भवति, किन्तु तस्य चैतन्यस्य अवच्छेदकत्वेन तत्र घटोऽपि भासते। तत्र चैतन्यं विषयत्वेन तत्र घटः विषयत्वेन न भासते, किन्तु विषयस्य अवच्छेदकत्वेन भासते इत्यभिप्रायः। तस्मात् प्रत्यक्षादीनां प्रामाण्यं घटे नास्ति। घटादिषु जडेषु पदार्थेषु तेषां प्रामाण्यमेव नास्ति। कुतः? तेषां चैतन्यस्य तेषां प्रमाणस्य विषयत्वम् एव नास्ति। प्रमाणानां विषयत्वं तु चैतन्ये एव अस्ति, किन्तु तस्य चैतन्यस्य अवच्छेदकत्वेन तत्र घटादिकं भासते, न तु विषयत्वेन। सर्वप्रमाणानां च अज्ञातज्ञापकत्वेनैव प्रामाण्यात्। प्रमाणानां प्रामाण्यं कथं भवति इति चेत् अज्ञातज्ञापकत्वेन प्रामाण्यं भवति। अत्र प्रमाणम् इत्युक्ते किं? यद् अज्ञातं वस्तु ज्ञापयति तदेव प्रमाणं भवति। इत्युक्ते प्रमाणानां प्रामाण्यम् अज्ञातज्ञापकत्वे एव वर्तते।
सर्वप्रमाणानाम् अज्ञातज्ञापकत्वेनैव प्रामाण्यात् इत्युक्ते यद्वस्तु अज्ञातं भवति तस्य यज्ञापकं तदेव प्रमाणम् इत्युच्यते। चैतन्यमेव अज्ञातं भवितुमर्हति इत्युक्ते यः अज्ञानस्य विषयो भवति, यः अज्ञानस्य विषयः स एव अज्ञातः इत्युच्यते। अज्ञातः इत्युक्ते अज्ञानस्य विषयः इत्यर्थः। अज्ञानस्य विषयः कः भवति? चैतन्यं भवति। तस्मात् अज्ञातं चैतन्यमेव। यदि अज्ञातं चैतन्यमेव भवति तर्हि प्रमाणव्यापारः चैतन्ये एव भवितुमर्हति। यद् अज्ञातस्य ज्ञापकं तदेव प्रमाणम्। अज्ञातं चैतन्यम् इत्युक्ते यत् चैतन्यस्य ज्ञापकं तदेव प्रमाणम् इत्यवगन्तव्यं भवति। इदानीं पूर्वपक्षी पृच्छेत् अज्ञातज्ञापकम् एव प्रमाणम् इति कुतः अवगम्यते? अज्ञातज्ञापकं प्रमाणम् अथवा अज्ञातस्य यद् ज्ञानं वर्तते तदेव ज्ञानं प्रमा। प्रमा इत्युक्ते अज्ञातस्य विषयस्य ज्ञानं, नाम पूर्वम् अज्ञातस्य विषयस्य यद् ज्ञानं भवति सा एव प्रमा इति प्रमायाः लक्षणम्। अज्ञातं वस्तु येन प्रमाणे येन ज्ञायते, येन करणेन ज्ञायते तदेव प्रमाणम् इति प्रमाणस्य लक्षणम्। एवं कुतः प्रमाणस्य लक्षणम् उच्यते? प्रमाणस्य लक्षणं नैयायिकैः अन्यथा उच्यते। प्रमायाः लक्षणं कथमुच्यते तैः? प्रमायाः लक्षणं नैयायिकरीत्या तद्वति तत्प्रकारकोऽनुभवः प्रमा इत्युच्यते। तद्वति तत्प्रकारकः अनुभवः प्रमा इति नैयायिकानां प्रमायाः लक्षणम्। तस्य करणं प्रमाणम् इति प्रमाणस्य लक्षणं, नाम प्रमाकरणं प्रमाणम् इति। तदेव कुतः नाङ्गीक्रियते? यदि तल्लक्षणं प्रमायाः स्वीक्रियते तर्हि तत्र अज्ञातत्वं न अपेक्षितं भवति। यदि अस्माकं वेदान्तिनां प्रमायाः लक्षणं स्वीक्रियते तर्हि तत्र अज्ञातत्वम् अपेक्षितं भवति। किन्तु यदि नैयायिकादीनां प्रमाणस्य लक्षणम् अङ्गीक्रियते तद्वति तत्प्रकारकः अनुभवः इति। तद्वति तत्प्रकारकः अनुभवः इत्युक्ते घटः, यदा अहं घटं पश्यामि तदा तत्र घटे घटत्वं वर्तते। घटे घटत्वं वर्तते इत्युक्ते घटः घटत्ववान् भवति। यः घटत्ववान् पदार्थः वस्तुगत्या यत्र घटत्वं वर्तते तस्मिन् घटे, तस्मिन् घटवति पदार्थे तत्प्रकारकः, तत्प्रकारकः नाम घटत्वप्रकारकः यः अनुभवो वर्तते, नाम घटे अयं घटः इति ज्ञानम्।
तादृशं ज्ञानं प्रमा इत्युच्यते नैयायिकैः। तद्वति तत्प्रकारकः अनुभवः प्रमा इति नैयायिकानां प्रमालक्षणम्। पूर्वपक्षी पृच्छति सा एव प्रमायाः लक्षणम् अत्रापि कुतो नाङ्गीक्रियते? यदि तल्लक्षणम् अङ्गीक्रियते तर्हि तत्र अज्ञातत्वांशः न अपेक्षते इत्यभिप्रायः। यदि अज्ञातत्वं न अपेक्षितं तर्हि जडेपि प्रमाणप्रवृत्तिः स्यात्। जडे अपि प्रमाणस्य प्रयोजनं स्यात् इति पूर्वपक्षिणः आशयः। तस्मात् वेदान्तिनां यः नियमो वर्तते सः भज्यते। वेदान्तिनां यः नियमः जडे अज्ञानं नास्ति इति, जडे प्रमाणप्रवृत्तिर्नास्ति इति सः भज्येत। तदा सिद्धान्ती ब्रूते यदि अस्माभिः प्रमायाः लक्षणे अज्ञातत्वांशः नाभ्युपेयते तर्हि स्मृतेरपि तदापत्तिरिति, नाम स्मृतेरपि प्रमात्वापत्तिः स्यात्। स्मृतिः अपि प्रमा इति अभ्युपेयं स्यात्। कुतः? स्मृतौ अपि तद्वति तत्प्रकारवत्वम् अस्ति, तद्वति तत्प्रकारकत्वम् अस्ति। स्मृतौ अपि यदि मया घटः स्मर्यते, ह्यो दृष्टः घटः इदानीं यदा मया स्मर्यते तदा तस्यां स्मृतौ तत्प्रकारकत्वं वर्तते। सः पूर्वदृष्टः एव घटः इदानीं स्मर्यते। तस्मात् पूर्वपक्षिणा उक्तं यत् प्रमायाः लक्षणं तत्तु स्मृतौ अपि वर्तते। तद्वति तत्प्रकारकं ज्ञानं प्रमा इति। किन्तु स्मृतेः प्रमात्वं पूर्वपक्षिणः अपि न इष्टम्। पूर्वपक्षी अपि स्मृतिं प्रमात्वेन स्वीकर्तुं नेच्छति। स्मृतिः प्रमा न भवति, भ्रमः अपि न भवति, स्मृतिस्तु विलक्षणा। यदि इदानीं सिद्धान्ती ब्रूते यदि प्रमा इत्युक्ते अज्ञातस्य ज्ञानम् इति न अभ्युपेयते तर्हि स्मृतेरपि तदापत्तिप्रसङ्गः भवति। नाम स्मृतेरपि प्रमात्वापत्तिः स्यात्। तन्निवारणार्थम् अस्माभिः प्रमायाः लक्षणे अज्ञातत्वांशो निवेशनीयः। तस्मात् सर्वेषामपि प्रमाणानां प्रवृत्तिः चैतन्ये एव भवति, अद्वैते एव भवति, अद्वितीये चैतन्ये एव भवति। तदंशे एव सर्वेषामपि प्रमाणानां प्रामाण्यं वर्तते। इत्यतः प्रत्यक्षादीनां प्रमाणानां अद्वैतज्ञानेन सह कोऽपि विरोधो नास्ति इति सिद्धं भवति।
तस्माद् अद्वैतज्ञानं केनचिदपि अन्येन प्रमाणेन कदाचित् बाधितं न भवति इति वेदान्तानां परमं तात्पर्यम् अद्वितीये ब्रह्मणि एव वर्तते इति सिद्धम्। एवं वेदान्तेषु सर्वत्र एवंविध विरोधे अयमेव परिहारः। एवं पूर्वोक्तरीत्या वेदान्तेषु सर्वत्र एवंविध विरोधे यदा प्रक्रियासु कश्चन विरोधो दृश्यते तदा अयमेव परिहारः। अयमेव परिहारः इत्युक्ते पूर्वोक्तः एव परिहारः। प्रक्रियायां वेदान्तस्य तात्पर्यं नास्ति, तस्मात् वेदान्तस्य तत्र प्रामाण्यं नास्ति। वेदान्तानां प्रामाण्यं तु अद्वितीये वस्तुनि एव अस्ति। ते सर्वे प्रक्रियाभेदाः पुरुषमतिकल्पिताः वेदान्तेन अनूद्यन्ते इति तत्र कापि हानिर्नास्ति इति विरोधपरिहारो भवति। तदाहुर्वार्तिककारपादाः। इदमेव अभिप्रेत्य वार्तिककारपादाः सुरेश्वराचार्याः स्वकीये वार्तिके एवमाहुः। यया यया प्रक्रियया यया यया भवेत् पुंसां व्युत्पत्तिः प्रत्यगात्मनि सा सैव प्रक्रिया ज्ञेया साध्वी सा चानवस्थिता इति। यया यया प्रक्रियया, यया यया अपि प्रक्रियया नाम तत्र प्रक्रियायाम् अस्माकम् आग्रहः नास्ति। यदि कश्चन अवच्छेदवादं स्वीकर्तुम् इच्छति स्वीकरोतु नाम, यदि कश्चन प्रतिबिम्बवादं स्वीकर्तुम् इच्छति स्वीकरोतु नाम, यदि कश्चन आभासवादम् इच्छति स्वीकरोतु नाम, यदि कश्चन एकजीववादम् इच्छति दृष्टिसृष्टिवादं तथापि अस्माकं चिन्ता नास्ति। यया यया प्रक्रियया पुंसां मुमुक्षूणां प्रत्यगात्मनि व्युत्पत्तिः स्यात्। प्रत्यगात्मनि व्युत्पत्तिः नाम ज्ञानं स्यात्, नाम अद्वैतज्ञानं स्यात्। अद्वैतज्ञानस्य साधनत्वेन या कापि प्रक्रिया गृह्यते सा सैव प्रक्रिया साध्वी ज्ञेया। सा सैव प्रक्रिया साध्वी, निर्दुष्टा, शोभना इति ज्ञातव्या। सा च अनवस्थिता। सा अनवस्थिता इत्युक्ते प्रक्रियायां स्वांशे प्रामाण्यं नास्ति। तत्र स्वांशे प्रामाण्यं नास्ति। प्रक्रियाणां स्वांशे प्रामाण्यं नास्ति। तेषां प्रामाण्यं कुत्र वर्तते इति चेत् अद्वितीये ब्रह्मणि एव वर्तते। यावत्ताः प्रक्रियाः अद्वितीयस्य ज्ञाने साधनानि भवन्ति, उपयुक्तानि भवन्ति, तावत् तासां प्रक्रियाणां तासु प्रक्रियासु कोऽपि दोषो नास्ति। याः कापि प्रक्रिया स्वीक्रियते
पुरुषबुद्ध्यनुसारेण पुरुषमतिभेदानुसारेण या काचिदपि प्रक्रिया स्वीक्रियते सा स्वीक्रियताम्। तत्र अस्माकम् आग्रहो नास्ति, तत्र दोषो नास्ति, सर्वाः अपि प्रक्रियाः अस्माकं सम्मताः एव। एवं चेत् द्वैतिनां प्रक्रिया अपि कुतो न स्वीक्रियते इति कश्चित् प्रष्टुं शक्नोति। द्वैतिनां वा नैयायिकादीनां वा प्रक्रिया सा अपि अस्माकम् इष्टा वा इति कश्चन प्रष्टुं शक्नोति। तदा सिद्धान्ती ब्रूते श्रुतितात्पर्यविषयीभूतार्थविरुद्धं च हेयम् एवेति शतशः उद्घोषितमस्माभिः। ये अन्येषां वादिनां याः प्रक्रियाः सन्ति ताः प्रक्रियाः श्रुतितात्पर्य ज्ञान अनुकूलाः न सन्ति। यथा नैयायिकानां प्रक्रिया वर्तते, मनः इति परमाणुपरिमाणम्, आत्मा इत्युक्ते आत्मनि गुणाः सन्ति, ज्ञानम् अपि आत्मनः गुणः इत्येताः विषयाः इत्येते विषयाः नैयायिकैरुच्यते। तत्तु श्रुतितात्पर्यविरुद्धं भवति। तस्मात् तादृशं यदुच्यते कैश्चित् वादिभिः ते हेयाः भवन्ति, तेन स्वीकर्तुं शक्यन्ते। श्रुतितात्पर्यविषयीभूतार्थविरुद्धं, यदि श्रुतितात्पर्यार्थविषयविरुद्धं किञ्चित् कैश्चिदुच्यते चेत् तद् हेयमेव, तत्तु साधनत्वेनापि स्वीकर्तुं न शक्यते, तत्तु हेयमेव, त्यक्तव्यमेव इति अस्माभिः शतशः उद्घोषितम्। एवं शतशः शतकृत्वः आचार्यैः उद्घोषितम्, प्रतिपादितम्। यत्किञ्चिदपि श्रुतिविरुद्धं भवति, श्रुतितात्पर्यविरुद्धं भवति, तत् अस्माभिः स्वीकर्तुं न शक्यते। प्रक्रियात्वेन अपि उपायत्वेन अपि स्वीकर्तुं न शक्यते इत्यभिप्रायः। तस्मान्न किञ्चिदेतत्, तस्मात् पूर्वोक्तैः हेतुभिः यत् पूर्वपक्षिणा यः आक्षेपः प्रदर्शितः, अत्र प्रक्रियासु भेदः अस्ति, तस्मात् किञ्चित् हेयं किञ्चित् उपादेयम् इति पूर्वपक्षिणा यः आक्षेपः प्रदर्शितः, सः आक्षेपः न किञ्चित्, एतन्न किञ्चित् नाम एतत् इत्युक्ते भेदांशादेः प्रामाणिकत्वाप्रामाणिकत्वकथा। भेदांशः प्रामाणिको वा अप्रामाणिको वा इति कथा, इति चर्चा। न किञ्चित् इत्युक्ते वृथा इत्यर्थः। नाम एतासु प्रक्रियासु कीदृशी प्रक्रिया प्रामाणिकी भवति, कीदृशी अप्रामाणिकी भवति इति ईदृशी चर्चा सा वृथा भवति, तस्य किमपि प्रयोजनं नास्ति इत्यर्थः। वृथा इत्युक्ते तस्याः प्रयोजनं नास्ति इत्यभिप्रायः। तदेवं संक्षेपेण
जीवेश्वर भेद व्यवस्थां प्रदर्शयति तदेवं जीवस्य उपाधिना अभिभूतत्वात् संसारोपलब्धिः परमेश्वरस्य तु उपाधिवशित्वात् सर्वज्ञत्वादिकम् इति सम्यक् उपपद्यते व्यवस्था। एवं जीवेश्वर व्यवस्थायाः जीवेश्वर भेद व्यवस्थायाः उपसंहारः क्रियते। सर्वासु अपि प्रक्रियासु एतावान् अंशः अविरुद्धः। एतावान् अंशः सर्वासु अपि प्रक्रियासु सामान्यः साधारण। तदेवं एवं पूर्वोक्ताभिः प्रक्रियाभिः जीवस्य उपाधिना अभिभूतत्वात् जीवः उपाधिना अभिभूतो भवति। नाम अज्ञानेन आवृतो भवति, अज्ञानेन वशीकृतो भवति। अज्ञानादि अनादि अज्ञानेन आवृतत्वात् इत्यर्थः। जीवः आवृतस्तिष्ठति। तस्मात् संसारोपलब्धिः, जीवस्य संसारोपलब्धिः अज्ञानवशात् जीवः संसारम् उपलभते, संसारम् अनुभवति। परमेश्वरस्य तु उपाधिवशित्वात् सर्वज्ञत्वादिकम् इति सम्यक् उपपद्यते व्यवस्था। परमेश्वरस्य तु जीवाद्विलक्षणस्य परमेश्वरस्य उपाधिवशात् उपाधिहेतोः सर्वज्ञत्वादिकम्, परमेश्वरः उपाधिवशात् सर्वज्ञत्वादिकं प्राप्नोति। सर्वज्ञत्वं, सर्वेश्वरत्वं, सर्वस्रष्टृत्वं इत्यादिकम् उपाधिवशात् प्राप्नोति। इत्येवम् उपाधिवशात् जीवेश्वर भेद व्यवस्था सम्यक् उपपद्यते। जीवेश्वर भेदः उपाधिकृतः न तु स्वरूपेण इत्येवं प्रक्रियाभिः प्रदर्श्यते। एवं जीवेश्वर विभाग व्यवस्था उपपादिता। इदानीं प्रतिकर्म व्यवस्था उपपादनीया भवति। प्रतिकर्म व्यवस्था इत्युक्ते यदि चैतन्यं सर्वत्र अस्ति, एकमेव चैतन्यं, तच्च चैतन्यं सर्वत्र वर्तते, सर्वव्यापि वर्तते। एवं चेत् सर्वैः सर्वे विषयाः सर्वदा ज्ञातव्याः भवन्ति। यः मम आत्मा, मम आत्मभूतं यत् चैतन्यं तत् केवलम् अत्रैव अस्ति इति न, तत्तु सर्वत्र वर्तते। यदि चैतन्यं सर्वत्र अस्ति तर्हि सर्वं तेन चैतन्येन सम्बद्धं भवति। अमेरिका देशे वा, जपान् देशे वा, इस्रेल् देशे वा यत्किञ्चिदप्यस्ति तत् सर्वं तेन चैतन्येन, मम आत्मना चैतन्येन सम्बद्धं भवति। इत्युक्ते
मया सर्वं सर्वदा ज्ञातव्यं भवति, किन्तु तथा अस्माकम् अनुभवो नास्ति। अस्माकम् अनुभवः कीदृशः? मया किञ्चित् वस्तु कदाचित् ज्ञायते, तदपि केनचित् प्रमाणेन ज्ञायते इति विषयभेदव्यवस्था वर्तते। प्रतिकर्मव्यवस्था इत्युक्ते कर्म कर्म प्रति इति प्रतिकर्म, तदेवात्रोच्यते। पठामः, ननु भवतु अविद्यावशात् जीवेश्वर विभाग व्यवस्था। इदानीं पूर्वपक्षी चोदयति, ननु अविद्यावशात् अविद्या हेतोः जीवेश्वर विभाग व्यवस्था भवतु। पूर्वपक्षिणा जीवेश्वर विभाग व्यवस्था स्वीकृता इदानीं, किन्तु पुनश्चोद्यते मानमेयादि प्रतिकर्म व्यवस्था तु कथम् इति चेत् उच्यते मानमेयादि प्रतिकर्म व्यवस्था नाम मानमेयादीनां, तत्र मानम् इत्युक्ते ज्ञानं, यथार्थ ज्ञानं, यस्य ज्ञानस्य प्रामाण्यं वर्तते तत् मानम् इत्युच्यते। ज्ञानम् इत्यर्थः। ज्ञानं मेयं, मेयम् इत्युक्ते विषयः, ज्ञानस्य विषयः। मानमेयादीनां प्रतिकर्म व्यवस्था, प्रतिकर्म व्यवस्था नाम कर्म कर्म प्रति, कर्म कर्म प्रति प्रतिकर्म। अत्र कर्म शब्देन विषयः विवक्षितः। नाम किंचित् ज्ञानं कंचिदेव मेयं, किंचिदेव मेयं विषयं कदाचित् जानाति इत्येवं व्यवस्था। तत् कथं सिद्ध्यति? कथम् इति चेत् उच्यते, तस्य उत्तरम् इदानीम् आरभ्यते। इतः परं प्रतिकर्म व्यवस्था उपपाद्यते। तत्र आदौ किञ्चित् अन्यदुच्यते। दृश्यत्वात् जडत्वात् विनाशित्वात् च परिच्छिन्ना अपि अविद्या अनिर्वचनीयत्वेन विचारासः आवरण विक्षेप शक्तिद्वयवती सर्वगतं चिदात्मानम् आवृणोति अंगुलिरिव नयन सन्निहिता सूर्यमण्डलम्। इदानीम् अविद्याम् अधिकृत्य आचार्यः किञ्चित् ब्रूते। अविद्या कीदृशी इति। दृश्यत्वात्, अविद्या दृश्या भवति, साक्षिणा दृश्यते। अविद्या साक्षिणः दृश्या भवति। जडत्वात्, अविद्या जडात्मिका भवति। विनाशित्वाच्च, अविद्या विनाशिनी भवति। तस्य विनाशः वर्तते। यद्यपि अविद्या अनादि, तथापि तस्याः अनन्तत्वं नास्ति, तस्याः सान्तत्वं वर्तते, विनाशित्वं वर्तते। एतैः त्रिभिर्हेतुभिः आत्मा परिच्छिन्ना इत्युच्यते। न
आत्मा न अविद्या परिच्छिन्ना। अविद्यायाः परिच्छिन्नत्वे एते त्रयो हेतवः प्रदर्शिताः। दृश्यत्वात् जडत्वात् विनाशित्वात् च परिच्छिन्ना इति। परिच्छिन्ना अपि अविद्या, अविद्या परिच्छिन्ना भवति। अत्र अविद्यायाः परिच्छिन्ना अपि अविद्या अनिर्वचनीयत्वेन, अविद्यायाः अनिर्वचनीयत्वं वर्तते। अनिर्वचनीयत्वेन विचारासः। अविद्या अनिर्वचनीया नाम सदसद्भ्याम अनिर्वचनीया, सदसद्भ्याम अनिर्वचनीया। अनिर्वचनीयत्वात् विचारासः। अविद्या विचारं न सहते। यदि केनचित् विचारः क्रियते, विचारं कृत्वा ज्ञानं प्राप्यते, तदा अविद्या नश्यति। तस्मात् अविद्या विचारासः। या अनिर्वचनीया भवति सा विचारं न सहते। अनिर्वचनीयं वस्तु विचारं न सहते। यथा रज्जुसर्पः, रज्जुसर्पः अनिर्वचनीयः, तस्मात् यदा विचारः क्रियते, विचारं कृत्वा ज्ञानं प्राप्यते, तदा अनिर्वचनीय वस्तुः, अनिर्वचनीयं वस्तु नश्यति। आवरण विक्षेप शक्तिद्वयवती इयम् अविद्या शक्तिद्वयवती भवति। केते शक्ति? आवरण विक्षेप, आवरण शक्तिः विक्षेप शक्तिः इति शक्तिद्वयं वर्तते। अत्र अविद्यायाः परिच्छिन्नत्वे श्रुतिः अपि प्रमाणं वर्तते। श्रुतिः स्मृतिः अपि प्रमाणं वर्तते। पादोऽस्य सर्वाभूतानि त्रिपादस्यामृतं दिवि। सर्वाभूतानि अस्य पादः। इति श्रुतिः अपि अविद्यायाः प्रमाण, अविद्यायाः परिच्छिन्नत्वे प्रमाणत्वेन वक्तुं शक्यते। तदेव प्रमाणीकृत्य विद्यारण्यपादैः पंचदश्याः द्वितीय प्रकरणे अप्युक्तं ब्रह्मण्येकदेशस्था माया इति। माया ब्रह्मणि एकदेशस्था वर्तते। ब्रह्मणः एकदेशे तिष्ठति। न कृत्स्न ब्रह्मवृत्तिस्था सा, किन्तु एकदेशभाक् इति किञ्चिदस्ति तत्र। न कृत्स्न ब्रह्मवृत्तिस्था शक्तिः किन्तु एकदेशभाक् इत्यस्ति इति मन्ये। स्पष्टं न स्मर्यते मया, किन्तु अयमेव अंशः तस्य द्वितीये प्रकरणे प्रतिपादितो वर्तते। असर्वगतत्व, अविद्या परिच्छिन्ना वर्तते, नाम सा अविद्या ब्रह्म न व्याप्नोति। ब्रह्मणि सर्वत्र सा अविद्या नास्ति इत्यभिप्रायः। सर्वगतं चिदात्मानम् आवृणोति। यद्यपि सा अविद्या परिच्छिन्ना, तथापि
अपरिच्छिन्नं सर्वगतं चिदात्मानं चैतन्यं परमात्मानं आवृणोति, सा शक्तिः आवृणोति। प्रायः आवरणं कथं भवति? एकस्य परिच्छिन्नस्य वस्तुनः अन्येन तस्य व्यापकेन परिच्छिन्नेन वस्तुना आवरणं भवति। एवम् अस्माकम् अनुभवः प्रायः। यथा मम शरीरं केन आव्रियते? मया वस्त्रेण आव्रियते। सः वस्त्रः मम शरीरादपि अधिकपरिमाणं स्यात्, नाम व्यापकं भवेत्। मम शरीरादपि दीर्घं यद्वस्त्रं वर्तते तदेव मम शरीरं आवृणोति। एवम् अस्माकम् अनुभवः। किन्तु अत्र परिच्छिन्ना अविद्या अपरिच्छिन्नम् आत्मानं कथम् आवृणोति? अल्पीयसी इयम् अविद्या महान्तम् आत्मानं कथम् आवृणोति इति प्रश्नः आयाति। तस्य उत्तरत्वेन उच्यते, अंगुलिरिव नयनसन्निहिता सूर्यमण्डलम्। नयनसन्निहिता अंगुलिः। मम अंगुलिं प्रातः यदा सूर्यमण्डलः महान् तिष्ठति, महान् सूर्यः तिष्ठति तत्र, प्रातःकालीनः सूर्यः। अनेकयोजन पर्यन्तं सूर्यमण्डलस्य विस्तारो वर्तते। तादृशं सूर्यमण्डलं कथं मम अंगुल्या आच्छादितुं शक्यते? कथं तस्य आवरणं कर्तुं शक्यते इति चेत्, मम नयनस्य समीपे अंगुलिः स्थाप्यते मया। यदा मम नयनस्य समीपे अंगुलिः स्थाप्यते तदा सूर्यमण्डलं मया द्रष्टुं न शक्यते। इत्युक्ते मम अंगुलिः सूर्यमण्डलम् आवृणोति। यद्यपि अल्पपरिमाणः अयम् अंगुलिः, तथापि महत्परिमाणं सूर्यमण्डलम् आवृणोति। तत्र चक्षुषः एव अंगुलिरिव नयनसन्निहिता सूर्यमण्डलम्। यथा नयनसन्निहिता अंगुलिः नाम नयनस्य समीपे स्थिता अंगुलिः यथा सूर्यमण्डलम् आवृणोति, अल्पपरिमाणा इयम् अंगुलिः महत्परिमाणं सूर्यमण्डलम् आवृणोति। तथैव यद्यपि अविद्या अल्पपरिमाणा भवति तथापि परिच्छिन्ना भवति, तथापि अपरिच्छिन्नम् आत्मानम् आवृणोति। इदानीं पूर्वपक्षी पृच्छेत्, अत्र यद् आवरणं भवति, अंगुल्या यद् आवरणं क्रियते तद् वस्तुगत्या सूर्यमण्डलस्य आवरणं न भवति, तत्तु चक्षुषः एव आवरणम्।
इति पूर्वपक्षी वक्तुं शक्नोति। तदा सिद्धान्ती ब्रूते न अत्र चक्षुषः आवरणं न भवति, अङ्गुल्या चक्षुः न आव्रियते, किं तर्हि सूर्यमण्डलमेव आव्रियते। तत् कथं ज्ञायते? मया मम अङ्गुल्या सूर्यमण्डलं न आव्रियते किन्तु चक्षुर्न आव्रियते किन्तु सूर्यमण्डलमेव आव्रियते इति कथं ज्ञायते इति चेत् पूर्वपक्षी वदति, सिद्धान्ती ब्रूते यदि अङ्गुल्या चक्षुषः आवरणं सम्पाद्यते तर्हि मम अङ्गुलिरेव न दृश्येत तत्र। यदि चक्षुषः आवरणं क्रियते तर्हि चक्षुषः वृत्तिरेव न स्यात्, चक्षुषः कार्यमेव न भवेत्। किन्तु चक्षुषः कार्यं भवति, तत्र किञ्चित् दृश्यते, मम अङ्गुलिर्दृश्यते इदानीं, किन्तु अङ्गुलेः अग्रतः यत् सूर्यमण्डलं वर्तते तत् सूर्यमण्डलमेव न दृश्यते इत्यतः एवं वक्तुं शक्यते, अङ्गुल्या चक्षुर्न आव्रियते किन्तु सूर्यमण्डलमेव आव्रियते इति। तत्र चक्षुषः एव आवरणे अङ्गुलेरप्यभानप्रसङ्गात्। यदि चक्षुषः एव आवरणं भवति तर्हि अङ्गुलेः अपि अभानं स्यात्, किन्तु अङ्गुलेः अभानं न भवति, अङ्गुलिस्तु भाति किन्तु सूर्यमण्डलं न भाति। तस्मात् चक्षुषः आवरणं नास्ति किन्तु सूर्यमण्डलस्यैव तत्र आवरणं भवति इत्यतः अयं दृष्टान्तः साधीयान् इत्यभिप्रायः। अग्रे पश्यामः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ।